नो रक्तेभ्यो करन्नमः प्रमुञ्चदन्वनस्तमुभयोरात्र्योर्जाम् यास्तते हस्तगिरवपराताहगमोपपा अवलत्यतनुष्पगुंसकस्रावशभदेषु ते निषेर्यकल्याणामुखा शिवानः सुमनापमा विद्यन्तनं कवर्तिनो विशल्योपानवागमुदा अनेशन्नस्येष आपुरस्य शङ्कतिः याते हेतर्मेरुत्थमहस्ते बभूवते तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मायुभागानाथताय दृष्टवे उपाभ्यामुदते नमो बाहुभ्यां तव तन्मने परिते तन्मनो हेतिरस्मान् वृणत्व विश्वतः अतो यगिषुरिस्तवारे अस्मन्निदेवितो शम्भवे नमः। नमस्ते अस्तु भगवन् महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय।